मम नाम प्रणयः। भवतः नाम किम्? मम नाम सन्दीपः। भवतः नाम किम्? मम नाम राकेशः। भवत्याः नाम किम्? मम नाम सुधा। मम नाम राधा। भवत्याः नाम किम्? मम नाम गीता। संबोधन अस्ति मम नाम पुल्लिङ्गे, स्त्रीलिङ्गे अपि मम नाम। बालिका पुरुषं यदि पृच्छति भवतः भवतः नाम। बालकः बालिकां पृच्छति भवत्याः नाम। सः विवेकानन्दः। कः विवेकानन्दः? सः विवेकानन्दः। सः आचार्यः। यदि दूरे अस्ति तर्हि सः प्रयोगः करणीयः। यदि समीपे अस्ति एषः कृष्णः, एषः कलामः, एषः भगतसिंहः। यदि समीपे अस्ति तर्हि सः एषः, सा सरस्वती, सा लक्ष्मीबाई, एषा मेरी कोम, एषा किरण बेदी, एषा सीतारमण। तत् नपुंसकलिंगे तत् पुष्पम्, एतत् पुष्पम्, तत् वाहनम्, तत् फलम्, एतत् पुस्तकम्, एतत् व्यजनम्। नपुंसकलिंगे तत् एतत्, पुल्लिंगे सः एषः, स्त्रीलिंगे सा एषा, सा बालिका, एषा बालिका, सा एषा का, तत् एतत् किम्, सः एषः कः। प्रश्नवाचक अस्ति। सः कः? सः बालकः। स एषः कः? एषः युवकः। सा का? सा महिला। एषा का? एषा बालिका। तत् किम्? तत् फलम्। एतत् किम्? एतत् पुष्पम्। अस्तु, अग्रे गच्छामः। अहं भवान् भवति। अहं वैद्यः। भवान् कः? अहं चिकित्सकः। अहं शिक्षकः। अहं वैद्यः। अहं छात्रः। अहं आरक्षकः। अहं गायकः। अहं यात्रिकः। अहं, मैं यात्रिक हूँ, मैं शिक्षक हूँ, मैं चिकित्सक हूँ। महिला, अहं शिक्षिका। अहं वैद्या। अहं आरक्षिका। अहं पाचिका। अहं स्त्रीलिङ्गे एतादृशं प्रयोगः। वस्तूनां नामानि स्मरन्तु। वस्तुओं के नाम आपको आसन्दः, चषकः, सः आसन्दः, सः चषकः, सः दन्तकुञ्चः, सः दन्तशीलः, सः शीलः, सा स्थालिका, सा कुटीका, सा छुरिका, सा इदानीं व्यजनमार्गम्, अतः तत् व्यजनम्। सा माला, सा गायिका, सा गायकः, सः वृक्षः, पुल्लिङ्गः अस्ति, विसर्गः इति प्रत्यये अस्ति, पुल्लिङ्गः अस्ति। सः चमसः, सः कण्डोलः, सः शुकः। अग्रे चलामः। स्त्रीलिङ्गे सा द्विचक्रिका, सा कपाटिका, सा सिक्तवर्तिका। प्रयोगे बहुधी सामग्री गृहे आवश्यकं भवति। सा अग्निपेटिका, सा भाटिका, सा लेखनी, सा अङ्कनी, सा गति, सा कूपी, सा दर्वी। इदानीं प्रपञ्चलिङ्गः अस्ति। तत् लोकयानं, तत् छत्रं, तत् कङ्कणं, तत् पुष्पं, तत् दीपं। स्मरणं करणीयम्। बालकः वा? बालिका वा? न, बालिका न, एषः बालकः। आं न किम्? बालकः वा? न, एषः बालकः। वैद्यः वा? शिक्षकः वा? शिक्षकः वा? आम्, एषः शिक्षकः। ध्वनि आ रही है? आवाज आ रही है?
गच्छति? अस्तु अस्तु, शिक्षकः शिक्षकः वा? आं शिक्षकः। शिक्षकः वा? न, शिक्षकः न, वैद्यः। पाचकः वा? आं पाचकः। दूरवाणी वा? आं दूरवाणी। आम नाम किम? प्रार्थना करनी है। सुनो तू, कैसे जैसा हम पूछा भी, जैसा पूछ रहा हूँ वैसा बोलिए। रक्षा अस्ति, अस्ति, रक्षा अस्ति, अस्ति, परम परम अस्ति, परम नास्ति, रक्षा अस्ति, परम नास्ति, चषकः अस्ति, आम चषकः अस्ति, जलम अस्ति, जलम नास्ति, जलम नास्ति, वृष्टि वृष्टि अस्ति, वृष्टि अस्ति, छत्रम अस्ति, छत्रम नास्ति, पुत्र। हरिओम, आप लोग अपना म्यूट करके रखिए, म्यूट करके रखिए, डिस्टर्ब हो रही है क्लास। वृक्ष, हाँ तो बंद करिए, नहीं तो मैं रिमूव कर दूंगा यहाँ से। वृक्षः तत्र अस्ति, वृक्षः कुत्र अस्ति? वृक्षः तत्र। युवकः युवकः कुत्र अस्ति? अस्ति। अक्षरधाम मंदिरं कुत्र अस्ति? देवः कुत्र अस्ति? सः वैद्यः, तस्य नाम राजेशः। सः शिक्षकः, तस्य नाम प्रभाकरः। सः छात्रः, तस्य नाम किशोरः। एतस्य नाम, एषः देवः, एतस्य नाम कृष्णः। एषः विज्ञानी, एतस्य नाम अब्दुल कलाम। सः एषः, तस्य एतस्य। आप लोग बात क्यों कर रहे हैं? मेरे को पता चल रहा है कौन बात कर रहा है, मैं रिमूव कर दूंगा नहीं। कौन है ये बातें कर रहा है मोबाइल पे? हाँ बताइए सर। क्लास चल रही संस्कृत वाली? हाँ अभी संस्कृत वाली चल रही है, ज्योतिष वाली 4:30 बजे है। मैंने जोड़ा तो था अभी इनको। चलो दोबारा कर देते हैं, कॉल कर देते हैं, कॉल। दशरथः, दशरथस्य पुत्रः, दशरथः, दशरथस्य पुत्रः रामः। कस्य पुत्र रामः? दशरथस्य पुत्रः रामः।
कस्य पुत्र गणेशः? अस्तु। कस्य पुत्रः अर्जुनः? कस्य पुत्रः कृष्णः? कृष्णः कृष्ण। कस्य पुत्रः अशोकः? कस्य पुत्रः अक्षकुमारः? अस्तु। कस्य पिता शिवः? उत्तमम्। कस्य पिता वसुदेवः? पिता पिता पिता। अस्तु। अग्रे गच्छामः। शिष्यः। परशुरामस्य शिष्यः कर्णः। कस्य शिष्यः एकलव्यः? कस्य शिष्यः विवेकानन्दः? कस्य शिष्यः रामः? कः वदति भवतः नाम? बालिका भवत्याः नाम? सुजाता। कुतः अस्ति? कहाँ से? कस्मिन् कक्षायां पठति? अस्तु, बहु उत्तमा बालिका अस्ति। बलरामः। कस्य शिष्यः दुर्योधनः? कस्य शिष्यः पद्मपादः? आदिशङ्करस्य। आदिशङ्करस्य। अस्तु। अग्रे गच्छामः। कस्य गुरु? कस्य गुरु परशुरामः? कस्य गुरु रामकृष्णः? विवेकानन्दस्य। कस्य गुरु वसिष्ठः? उत्तमम्। कस्य गुरु बलरामः? इदानीं पत्नी। दशरथस्य पत्नी कौसल्या। शिवस्य पत्नी उमा। कस्य पत्नी कुंती? उत्तमम्। भवत्याः नाम किम्? आपका नाम? मीना रानी। उत्तमं, बहु उत्तमं वदति भवती संस्कृतं। भवती तो ज्योतिषी अस्ति, इदानीं संस्कृतं वदति। अस्तु। कस्य पत्नी सुभद्रा? उत्तमं। कस्य पत्नी अरुन्धति? उत्तमं। कस्य पत्नी अरुन्धति? उत्तमं। कस्य पत्नी मंदोदरी? उत्तमम्। इदानीं पतिः कौसल्या। स्त्रीलिङ्गे ध्यान दातव्यमस्ति। कौसल्या, कौसल्यायाः। कौसल्यायाः, उमायाः, कुन्त्याः, सुभद्रायाः, अरुन्धत्याः, मन्दोदर्याः। कौसल्यायाः पति दशरथः। कस्याः पति शिवः? उत्तमम्। कस्याः पति पाण्डुराजः? कस्याः पति वसिष्ठः? धतिया नहीं, धत्याः। अरुन्धत्याः। आधा क्या हो जाएगा?
त्याः कस्याः पति अर्जुनः? नहीं नहीं नहीं, हाँ, उत्तमम्। कस्याः पति रावणः? उत्तमम्। अग्रे पुत्र गंगा, गंगायाः पुत्रः भीष्मः, कस्याः पुत्रः लक्ष्मणः? उत्तमम्। कस्याः पुत्रः कृष्णः? नहीं, देवक्याः, आधा आधा का कर दीजिए, देवक्याः। हाँ बिल्कुल, एक ही मात्रा जाएगी और का आधा हो जाएगा, देवक्याः। पुनः बोलो तो, देवक्याः पुत्रः। उत्तमम्। कस्याः पुत्रः गणेशः? कस्याः पुत्रः कर्णः? कस्याः पुत्रः भरतः? इदानीं माता भीष्मस्य माता गंगा, कस्य माता सुमित्रा? कस्य माता देवकी? कस्य माता पार्वती? कस्य माता कुंती? कर्णस्। तो कस्य माता केकई? तमम। किम किम आवश्यकम? आवश्यकम सुखम आवश्यकम, आम सुखम आवश्यकम, सुखम आवश्यकम, आम सुखम आवश्यकम, धनम आवश्यकम, आम धनम आवश्यकम। संपूर्ण वाक्य, आम धनम आवश्यकम, आरोग्यम आवश्यकम, गृहम आवश्यकम, भोजनम आवश्यकम, संस्कृतम आवश्यकम, रसगोलकम आवश्यकम, आवश्यकम, मास्तु, औषधम, मास्तु, औषधम, मास्तु, दुःखम, नष्टम, विघ्नम, मरीचिका, दंडः, मास्तु। आम आवश्यकम, मास्तु। ये कोई चीज चाहिए, आम आवश्यकम, नहीं चाहिए, मास्तु। बालकः युवकः गच्छति, युवकः किं करोति? युवकः आगच्छति, युवकः किं करोति? युवकः पठति, युवकः किं करोति? युवकः लिखति, युवकः किं करोति? बालिका किं करोति? खादति। बालकः किं करोति? पिबति। बालकः किं करोति? बालकः उपविशति, बालकः उत्तिष्ठति, गच्छति, पठति, लिखति, हसति, संख्यावाचनं करणीयम्। अस्तु, इदानीं संख्यावाचनम्। एकं, द्वे, त्रीणि, चत्वारि,
इदानीं समयः कः समयः पञ्चवादनं कः समयः इदानीं सपाद सपाद पञ्चवादनं सपाद पञ्चवादनं कः समयः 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 इदानीं सार्धपञ्चवादनं सार्धपञ्चवादनं कः समयः इदानीं पादोन पञ्चवादनं कः समयः हाँ वदतु वदतु किं वदति मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् न भोगभवने रमणीयम् न च सुखशयने शयनीयम् अहर्निशं लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् इदानीं बालकः सः बालकः युवक वैद्यः सः वैद्यः ध्वनि आगच्छति सः अश्वः पुल्लिंग अस्ति इदानीं स्त्रीलिंगे सा वैद्या सा बालिका सा बालिका अवकरिका सा स्थालिका सा शाटिका
इदानीं नपुंसकलिङ्ग तत् छत्रं तत् क्रीडनकं खिलौना तत् मित्रं व्यजनम् इदानीं युवकः युवकः युवकाः युवकः युवकाः सैनिकः सैनिकाः सैनिकः सैनिकाः एकवचन बहुवचन वैद्यः वैद्याः पाचकः पाचकाः वृक्षः वृक्षाः वृक्षाः लंबा खींचा करो वृक्षाः स्यूतः स्यूताः आरक्षकः आरक्षकः छात्रः मार्गः आसन्दः ग्रामः इदानीं शिक्षिका शिक्षिकाः शिक्षिकाः शिक्षिका शिक्षिकाः बालिका माला कपाटिका वैद्या आरक्षिका महिला बालिका पेटिका शाटिका जननी जनन्याः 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 भगिनी भगिन्याः भगिन्याः भगिनी भगिन्याः नर्तकी नर्तक्याः नर्तक्याः तपस्विनी तपस्विन्याः द्रोणी द्रोण्याः लेखनी लेखन्याः इदानीम् अंकनी घटी नदी नद्यः नद्यः बड़ा आ रही है इसमें नद्यः नगरी नगर्यः नगरी कर्तरी पुष्पम पुष्पम पुष्पाणि फलम कंकणम फलम करवस्त्रम करवस्त्रम सः बालकः सः बालकः ते बालकाः सः बालकः ते बालकाः सः बालकः ते बालकाः के बालकाः के सः बालकः ते बालकाः सः वैद्यः सः आरक्षकः सः अर्चकः सः छात्रः सः शिक्षकः सा बालिका ताः
बालिकाः ताः बालिकाः सा बालिका ताः बालिकाः ताः बालिकाः प्रथमं बालिकाः काः उत्तमं सा शिक्षिका सा वैद्या सा आरक्षिका आरक्षिकाः सा तंत्रज्ञा सा महिला उत्तमं बहुत्तमं सा गृहिणी ताः गृह्ण्याः काः गृह्ण्यः सा भगिनी भगिन्यः सा भगिनी नीनाजी भवती वदतु सा जननी सुजाता भवती तूष्णीं भवतु नीनाजी भवति सा नर्तकी सुजाता भवती तूष्णीं भवतु भवती मा वदतु अन्या वदिष्यति नीनाजी सा नर्तकी सा अभिनेत्री सा तपस्विनी तत पुस्तकम् अलकाजी अस्ति अलकाजी अलका तर्हि भवती वदतु तत् पुस्तकं तानि पुस्तकानि कानि पुस्तकानि उत्तमं तत् पुष्पं तत् फलं तत् पर्णं तत् उत्तमं तत् वाहनं तत् यन्त्रं तानि यन्त्राणि सः ते सः ते सा ताः ता तत् किम् उपासना जी अस्ति सर्वे म्यूट कर बंधु अपने अपनी ध्वनि म्यूट कर लीजिए प्लीज सबने खोल लिया म्यूट करिए हाँ उपासना जी है हाँ ते बालकाः उत्तमम् एते वैद्याः एते के उत्तमम् ताः शिक्षिकाः काः शिक्षिकाः एताः नर्तक्याः काः नर्तक्याः तानि कंकणानि तानि तानि एतानि पुष्पाणि एतानि कानि उत्तमम् सः परिवर्तनं करोतु परिवर्तन बहुवचन एषः सा एषा तत् एतत् भाविस्कन्दी अस्ति विजय भाविस्कन्दी तर्हि भवतः सह वार्ता करोमि एक वचनं वदामि भवान् बहुवचनं वदतु कः वदतु का का
किम भवान भवती अहम वयम। विपरीतम करणीयम अस्ति। एक बहुवचन था, एक वचन। एक काहा कानी भवन्तः भवत्यः वयम। बहु उत्तमम्। अग्रे इदानीं मीनाजी पुनः आगच्छति। सैनिकः मीना दानी जी सैनिकः सैनिकः गायक सैनिकाः एते के गायकाः। मीना जी बहुवचन के नर्तकाः के आसन्दाः एते के चषकाः। हमें तो दिख हमें तो दिख रही है। आपको क्यों नहीं दिख रही? हमें तो दिख रही है। हाँ चषकाः के चषकाः एते चषकाः एते के स्यूताः स्यूताः एते के नद्याः एते के एताः काः एताः गायकाः। समवाक्यम् एताः काः एताः महिलाः एताः काः एताः काः एताः बालिकाः एताः काः स्थालिकाः एताः काः न एताः गन्धवर्तिकाः अगरबत्ती गंधवर्तिका। हाँ गंधवर्तिका। इसलिए मैं बोला था कि नोट पेन रख के बैठिए, कोई शब्द ऐसे आते हैं नोट करिए, रोज उपयोग आती है चीज, थोड़ा हमारे अभ्यास में आ जाए। गंधवर्तिका एताः गंधवर्तिकाः एताः काः एताः काः स्थिकाः देव्याः एताः लक्ष्मीदेव्याः एताः नर्तक्याः एताः काः तृप्ति जी अस्ति तृप्ति सीजल जी तृप्ति संगल जी अस्ति नास्ति प्रतिभा जी अस्ति अंगे भी तो नहीं बोलेंगे। सरिता जी विजय शर्मा अरे भवती वदतु उपासना जी भवती वदतु एताः भगिन्याः ताः भगिन्याः एताः काः द्रोण्याः बहुवचन अस्ति न एताः काः जनन्याः विजय विजय शर्मा अस्ति
मेजर शर्मा वदति उत्तमम् एताः कः एताः कूप्याः एताः काः एताः काः व्यक्त्याः अस्तु इदानीं संख्यावाचक प्रयोग करणीयः अस्ति अस्ति न अस्ति सन्ति सैनिकः अस्ति सैनिकाः सन्ति सैनिकः अस्ति सैनिकाः सन्ति कः अस्ति वैद्यः अस्ति वैद्याः सन्ति शिक्षकाः सन्ति वृक्षः सन्ति स्यूतः स्यूतः अस्ति सन्ति सन्ति अग्रे कः अस्ति सन्ति माला अस्ति मालाः सन्ति कपाटिका अस्ति कपाटिकाः सन्ति सन्ति जननी अस्ति जनन्यः सन्ति भगिनी अस्ति सन्ति उत्तमम् कति सन्ति कति संख्या कति वैद्याः सन्ति वदतु उत्तमम् अन्ये अपि वदन्तु कति स्यूताः सन्ति सन्ति कति वृक्षाः सन्ति कति चषकाः सन्ति कति आसन्दाः सन्ति विंशति विंशति आसन्दाः आसन्दाः कति आसन्दाः सन्ति विंशति आसन्दाः सन्ति कति उत्पीठिकाः सन्ति उत्तमं कति कपाटिकाः सन्ति कति सिक्तवर्तिकाः सन्ति संपूर्ण वाक्य वक्तव्यं संपूर्ण सप्त सिक्तवर्तिकाः सन्ति सिक्तवर्तिकाः सिक्तवर्तिका सिक्त ऐसे सिक्तवर्तिका कति स्थालिकाः सन्ति षड् स्थालिकाः सन्ति कति अंकन्यः सन्ति 10 अंकन्याः 10 अंकन्यः किशोर जी संपूर्ण वाक्य पूर्ण वाक्य उत्तमम् कति कूप्याः सन्ति उत्तमम् कति द्रोण्याः सन्ति
कति दूरवाणी यंत्राणि यंत्रं सन्ति। कति वस्त्राणि सन्ति। कति कन्दुकानि सन्ति। कति पुस्तकानि सन्ति। कति छत्राणि सन्ति। इदानीं सप्तमी। वृक्षः वृक्षः अस्ति किमस्ति। हस्तः अस्ति किमस्ति। वृक्षः कुत्र अस्ति। वृक्षः वृक्षः हस्ते। हस्तः हस्ते। रामः रामे। रामः रामे। हस्तः हस्ते। आसन्दः आसन्दे। हम लोग वैसे नहीं पढ़ाते ना। हम लोग वैसे नहीं पढ़ाते, हम ऐसे पढ़ाते। जब हमने पढ़ाई स्टार्ट की थी, जब शुरू में सबसे पहले हम लोगों आता कि रोटी दूध पानी, तो हमको मम्मी ने लिखवाया नहीं था, डायरेक्ट पढ़ा दिया था। तो हम भी आपको डायरेक्ट पढ़ा रहे हैं। तो हम लिखाई वाली पढ़ाई में विश्वास नहीं करते, हम तो उस पढ़ाई में विश्वास करते हैं जो बचपन में हम अपने आप हिंदी बोलना सीखे। तो ऐसे अगर बचपन से हमको संस्कृत बोला जाता तो हम संस्कृत भी बोलने लगते। लिखा पढ़ी में लगता हो गया, ये सब सीख ही नहीं पाए। आज तू अग्रे चला। जलम जलम अस्ति। चषकः अस्ति। चषकः चषके। चषकः चषके। जलम जलम कुत्र अस्ति। जलम चषके अस्ति। जलम कुत्र अस्ति। जलम चषके अस्ति। छात्रः प्रकोष्ठः। छात्रः प्रकोष्ठे अस्ति। देवः मंदिरम। देवः मंदिरे अस्ति। युवकः कार्यालयः। युवकः कार्यालये अस्ति। माता गृहं। माता गृहे अस्ति। दूरवाणी कोशः। दूरवाणी कोशे अस्ति। दूरवाणी कुत्र अस्ति। कोशे अस्ति। वाटिका। वृक्षः फलं। फलं कुत्र अस्ति। वृक्षः वृक्षे। फलं कुत्र अस्ति। फलं वृक्षे। फलं नीडः। नीडः घोषणा। नीडः। नीडं कुत्र अस्ति। वृक्षे अस्ति। बानरः। बानरः कुत्र अस्ति। वृक्षे अस्ति। वृक्षः। वृक्षः कुत्र अस्ति। वृक्षः। बेलः। बेलः कुत्र अस्ति। वृक्षे। पुष्पाणि कुत्र सन्ति। पुष्पाणि उद्याने। उद्यानम् उद्याने। उद्याने सन्ति। शुकः खगः। खगः उद्याने सन्ति। खगः कुत्र अस्ति। खगः उद्याने। पर्णानि। पर्णानि कुत्र सन्ति। उद्याने सन्ति। सर्पः। सर्पः जलम। सर्पः जले अस्ति। शुकः। शुकः वृक्षे अस्ति। शुकः कुत्र अस्ति। प्रकोष्ठः प्रकोष्ठे। प्रकोष्ठः देवालयः। समुद्रः। स्यूतः। आसन्दः।
घटः घटे उत्तमम् कार्यालय हाँ वदतु प्रकोष्ठ माने कमरा रूम कार्यालयः कार्यालये कार्यालयः ग्रन्थः कण्डोलः कण्डोले न पृच्छति कण्डोला इत्युक्ते किम् कण्डोला इत्युक्ते किम् दलिया कोई सामान रखने का पात्र देशः देशे तटः जानते हैं तटः क्या होता है चटाई दरी तट इत्युक्ते दरी चटाई विद्यालयः बट्का घटा इत्युक्ते बट्का आंसर विद्यालयः विद्यालयी इनके अर्थ नहीं मालूम है अभी जान लो क्योंकि बाद में हिंदी नहीं बोलना है संस्कृत ही बोलना है वो नहीं बोल पाएंगे जब हम उनकी संस्कृत आती होगी ठीक है इधर पश्यतु लावणिकम लावणिकम नमकीन लावणिकम कचूले अस्ति लावणिकम कुत्र अस्ति लावणिकम कचूले दधी दधी कुत्र अस्ति दधी कचूले संयावकम हलवा हलवा संयावकम संयावकम कुत्र अस्ति कचोले अस्ति अस्ति स्थालिका स्थालिका स्थालिकायां स्थालिका स्थालिकायां स्थालिकायां भोजनम अस्ति भोजनम कुत्र अस्ति भोजनम स्थालिकायां अस्ति भोजनम स्थालिकायां अस्ति ओदनम चावल ओदनम कुत्र अस्ति ओदनम अस्ति कचोलः कचोलः पायसम खीर पायसम कुत्र अस्ति कचोले कचोले अस्ति कचोले शाकम कुत्र अस्ति कचोले अस्ति ते मनम कड़ी कड़ी अस्ति ते मनम ऐसा तो नहीं मन में स्वाद आ रहा हो खाने का ते मनम कुत्र अस्ति ते मनम कचोले अस्ति कचोले कचोले अस्ति उपसेचनम चटनी उपसेचनम कचोले अस्ति उपसेचनम कुत्र अस्ति नर्तकी मंदिरम नर्तकी मंदिरे अस्ति नर्तकी कुत्र अस्ति मंदिरे अस्ति वाटिका वाटिकायां कपाटिका कक्षा वाटिका सभा शाला पाकशाला पत्रिका माला पेटिका संचिका माला उत्पीठिका दिनदर्शिका शाखा वार्ता परीक्षा कपाटिका कपाटिका हरिओम कपाटिका वस्त्रम कपाटिकायाम अस्ति वस्त्रम वस्त्र कहाँ रखती हो अलमारी में वस्त्रम कपाटिकायाम अस्ति छात्रः कक्षायाम अस्ति पुष्पाणि वाटिकायां सन्ति जनाः क्या
संचिका कॉपी, कॉपी फाइल फाइल। पत्राणि संचिकायां सन्ति, पत्राणि संचिकायां सन्ति, वस्त्राणि पेटिकायां सन्ति, उत्पीठिका उत्पीठिका, लेखनी उत्पीठिकायाम् अस्ति, दिनदर्शिका डायरी, वार्ता दिनदर्शिकायाम् अस्ति, वार्ता समाचार पत्र, अद्यतन वार्ता समाचार वार्तायाम् अस्ति, परीक्षा है ना, नौका नौका अस्ति, किमस्ति, नदी अस्ति, नदी किमस्ति, नदी, नौका नद्याम् अस्ति, नौका कुत्र अस्ति, लेख पुनः पूर्णी, एतस्य नाम अस्ति पुनः पूर्णी, लेखनी, पुनः पूर्णी लेखनी, पुनः पूर्णी लेखन्याम् अस्ति, पुनः पूर्णी कुत्र अस्ति, अस्ति, लेखनी लेखन्याम्, द्रोणी कूपी कूप्याम्, अंगुली अंगुल्याम्, घटी घट्याम्, वीथि वीथ्याम्, प्रदर्शनी काशी, विश्वनाथ मंदिरं कुत्र अस्ति, उत्तमम्, देहली, कुतुब मीनार कुत्र अस्ति, दिल्ल्याम् अस्ति, दूरवाणी दूरवाण्याम्, दर्वी दर्भ्याम्, सूची कदा कदा दिनचर्या, भवान् कदा उत्तिष्ठति, अहं 6 वादने, न न न न न अहं 6 वादने उत्तिष्ठामि, भवती कदा उत्तिष्ठति, अहम्, उत्तमम्, भवती कदा दन्तधावनं करोति, वादने 7:30 वादने दन्तधावनं करोमि। किशोर महोदय, भवान् कदा योगासनं करोति, करोमि, अहं 7:00 योगां करोमि, भवान् कदा, विजय बालेश्वर जी, विजय जी, भवान् कदा स्नानं करोति, उत्तमम्, अहं 8:30 स्वल्पाहारं करोमि, उपासना जी, भवती कदा स्वल्पाहारं करोति, स्वल्पाहारं करोमि, जी, अलका जी, भवती कदा विद्यालयं गच्छति, नववादने इदानीं वयं पठितवन्तः, कूपी कूप्यां, शिक्षकः शिक्षके, हस्तः हस्ते, वादनं वादने, वादने, अहं 5:00 चायं पिबामि, भवती कदा चायं पिबति, उत्तमम्, भवती कदा क्रीडति, क्रीडामि क्रीडां करोमि, भवन्तः कदा दूरदर्शनं पश्यन्ति, उत्तमम्,
पश्यामि पश्यामि तो अहं भवन्तः कदा भोजनं कुर्वन्ति? करोमि उत्तमं। भवान् कदा पठति? भवन्तः कदा शयनं कुर्वन्ति? शयनं करोमि। वासराणां नामानि। अद्य कः वासरः? अद्य भानुवासरः। अद्य कः वासरः? रविवार इत्युक्ते रविवार वासरः वासरः। श्वः कः वासरः? सोमवासरः। अग्रे मंगलवासरः। अग्रे बुधवासरः। तदग्रे गुरुवासरः। शुक्रवासरः। शनिवासरः। अद्य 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 कः वासरः? अद्य स्वः। अद्य स्वः। परश्वः। प्रपरश्वः। अद्य स्वाहा स्वाहा परस्वाहा प्रपरस्वाहा। ये आप लिख लीजिए, ये आप लिख लीजिए, अगली कक्षा में होगी पढ़ाई। अद्य अद्य माने आज, अद्य। स्वाहा माने आने वाला कल, स्वाहा। परस्वाहा यानी परसों आने वाला। प्रपरस्वाहा नरसों आने वाले से आने वाला कल। ठीक है। फिर अद्य आज। यह बीता हुआ कल। यह शनिवासरः। परह्यः शुक्रवासरः। परप्रह्यः गुरुवासरः। इदानीं चतुर्वादनम्। अद्य रविवासरः। श्वः सोमवासरः। परश्वः भौमवासरः। प्रपरश्वः बुधवासरः। अद्य रविवासरः। यः शनिवासरः। परह्यः भानुवासरः। प्रपरह्यः शनिवासरः। अस्तु, अद्यतनकक्षा अत्र समाप्ता भवति।